Krishna Guruji. Now I am going to chant Vedic mantras, that is Shanti Mantra part 3. Apohishtamayo bhuvastana urjedadhatana maheranaya chakshase yo vah shivatamorasastasya bhajayate hanaha ushatiriva mataraha तस्मा अरङ्गमामरो यस्य क्षयाय जिन्वथा आपो जनयथा चनः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता शुचगुं शमयतु अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु द्यौः शान्ता सादित्येन शान्ता सा मे शान्ता शुचगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्ति रापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरस्वः शान्तिः पुरुषः शान्तिर्ब्रह्मः शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्ति शान्तिर्मे अस्तु शान्तिः तयाः गुं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः एह श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनुत्तिष्ठन्तु मामागश्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहासिषुः. हरे कृष्ण गुरुजी.